हरि ओम्। भवत्याः नाम किं? मम नाम पूर्णिमा भूया। अस्तु, भवत्याः गृहं कुत्र? मम गृहं नामखाना। नामखानायाम्। नामखानायाम्। अस्तु, भवत्याः गृहे कति जनाः सन्ति? मम गृहे पिता माता भ्राता भगिनी भगिनी च सन्ति। भगिनी च सन्ति। भवती कस्यां श्रेण्यां पठति? मम अहं अहं कोन विद्यालयतः सेमिस्टर्। कस्यां श्रेण्यां पठति? अहं प्रथम सेमिस्टरे पठामि। प्रथम सेमिस्टर् मध्ये पठामि। भवती कस्मिन् महाविद्यालये पठति? अहं सुन्दरवन महाविद्यालये पठामि। सुन्दरवन महाविद्यालये पठामि। अस्तु अस्तु अस्तु, नमस्कारः, गच्छतु।